हरिः ओम् शुभोदयम् स्वागतं सर्वेषाम् अस्माकं गीता संस्कृत पाठशालायाः त्रयोदश वार्षिकोत्सवे नमस्काराः श्रीनाथमहोदय नमस्कार स्वागतम् स्वागतम् भगवतीं सरस्वतीं वेदञ्च प्रशस्त्रं कृत्वा अग्रे गच्छामः। दीपप्रज्वालितो भवन्तु। सूर्यकुमारी महोदयं प्रार्थयेऽहम्। नमस्कारः महोदय। नमस्काराः। सरस्वत्याः वेदे एवं भवति दीपप्रज्वलनं कुर्वन्तु। ॐ उद्दीप्य स्वजातवेदोपघ्नं निरुतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिशा। ॐ मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु। ॐ यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितै यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया वायुवश्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रभत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवीः पद्यन्यसूवरीः पुत्रभत्वाय मे सुता अपाश्नुष्णिमपारक्षः अपाश्नुष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजीतागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशता शिवानश्यन्तमा भवन्तु दिव्या आपवोषधयः सुमुर्डीका सरस्वती माते व्योमसन्दृशी। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। धन्यवादाः महोदय तीव्र आनन्दम् अनुभवामि। त्रयोदश वार्षिक सभायाः स्वागतं व्याहरामि। युष्माकं कृते 12 वर्षेभ्यः पुरस्कृतः सभा निर्वर्तयितुम् अतीव अस्मिन् देशे गहनः भवति इति अहं मन्ये। अग्रे भवन्तु। द्वितीय पुष्करस्य आरम्भः समयः आसीत् इति अहं मन्ये। अग्रे अनेकानि पुष्कराण्यपि व्याहरन्तु सञ्चालयन्तु इति अहम् आशासे।
धन्यवादाः महोदय। सर्वे श्रीनाथमहोदयं प्रायः जानन्ति एव। श्रीनाथमहोदयः शर्मसोदरौ द्वौ अपि अस्माकं चिरकालमित्रे, बहुवर्षेभ्यः अस्मान् वेदाशीर्वचनैः अस्मान् पुनीतान् कुर्वद्भ्यः अधीतवेदेभ्यः, अधीतवेदाः, पठित सर्वशास्त्राः, वेदांगपारंगताः महदेव श्रीनाथ शर्मा सोदरौ अस्माकं मित्रे बहुवर्षेभ्यः प्रेम्णा अस्माकं कार्यक्रमेषु सर्वेषु आगतवद्भ्यः आगच्छद्भ्यः द्वयोः प्रेम्णा सविनयं धन्यवादान् समर्पयामि। महान् आनन्दः। ते पूजा कार्यक्रमेषु सदा व्यस्ताः भवन्ति चेदपि केवलं सरस्वती देव्याः करुणया अस्मान् एवं वेदवचनैः आशीर्वचनैः पुनीतान् कर्तुं प्रतिवर्षमपि आगच्छन्ति इति अस्माकं सौभाग्यं। So the Sharma brothers, they are not just purohitas, archakas. They do that, of course, a great job. They are actually PhDs in Sanskritam. PhDs in Sanskritam, a rare thing. Saraswati Putraha, and they are blessing us for many years. Gita Samskrita Patashala, we are blessed. Dhanyavada. धन्यवादाः महोदय। Ananda.